ईपीजी पाठशालायां भवतां शमेषां स्वागतम्। अहमस्मि राजकुमारमिश्रः। अहं साम्प्रतं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणासंस्कृतविद्यापीठे हरियाणास्थे सहायकाचार्यपदे कार्यरतोऽस्मि। भवन्तः काव्यप्रकाशस्य चतुर्थ उल्लासं तत्रापि रससन्दर्भं पठन्ति। मम्मटः स्वकीये ग्रन्थे काव्यप्रकाशे एतान् वादान् निरूपयति। चतुर्थः वादः यः वर्तते तस्य नाम वर्तते अभिव्यक्तिवादः। अभिव्यक्तिवादस्य अस्य चिन्तकः अस्ति आचार्य अभिनवगुप्तः। आचार्य अभिनवगुप्तः महान् काव्यशास्त्री वर्तते। सः आलङ्कारिकशैल्या तावत् रसस्य अनुभूतिविषयं स्थापयति। अयं सिद्धान्तः सर्वोत्तमः सिद्धान्तः वर्तते। एतादृशः निर्णयः कथं जायते यत् कस्य सिद्धान्तः सर्वोत्तमः वर्तते, कस्य सिद्धान्तः शिथिलः वर्तते, कस्य सिद्धान्तः शिथिलतरः वर्तते, कस्य च सिद्धान्तः शिथिलतमः वर्तते। तर्हि अहं भवतः सर्वान् अवबोधयामि यत् विवेचनक्रमानुसारेण भवन्तः तावत् जानीयुः यत् कस्य सिद्धान्तः शिथिलः, कस्य सिद्धान्तः शिथिलतरः, कस्य सिद्धान्तः शिथिलतमः वर्तते। यतोहि मम्मटेन सर्वप्रथमं भट्टलोल्लट्टस्य उत्पत्तिवादाख्यः सिद्धान्तः उपस्थापितः स्वग्रन्थे। अस्मिन् सिद्धान्ते महती न्यूनता वर्तते। अतः अयं सिद्धान्तः मम्मटेन सर्वप्रथमं तावत् उपस्थापितः। अस्मिन् सिद्धान्ते अन्येभ्यः सिद्धान्तेभ्यः तावत् अधिकः दोषः वर्तते। अतः अल्पगुणत्वात् अयं तावत् प्रथमः सिद्धान्तः वर्तते यस्मिन् सिद्धान्ते अनेके दोषाः वर्तन्ते। अतः भट्टलोल्लटस्य उत्पत्तिवादाख्यः सिद्धान्तः सर्वेभ्यः सिद्धान्तेभ्यः तावत् दुष्टतरः सिद्धान्तः वर्तते, अल्पगुणवान् वा सिद्धान्तः वर्तते। तदनन्तरं द्वितीयः सिद्धान्तः वर्तते तावत् श्रीशङ्कुकस्य अनुमितिवादः। अयं हि अनुमितिवादः भट्टलोल्लटापेक्षया किञ्चित् अधिकं गुणं धत्ते। एतदर्थम् अयं द्वितीयक्रमे उपस्थापितः वर्तते सिद्धान्तः मम्मटेन। पुनश्च तृतीयः सिद्धान्तः भट्टनायकस्य भुक्तिवादः वर्तते। एतस्मिन् सिद्धान्ते सामाजिकाय रसानुभूति कृते स्थानं प्रदत्तं वर्तते। सामाजिकाय रसानुभूतिः कथं भवति एतदर्थं तावत् उपायः नवीनेन विधिना चिन्तितः वर्तते। अतः प्राग्वर्तिनोः द्वयोः सिद्धान्तयोः अपेक्षया अस्मिन् अधिकः गुणः वर्तते। तस्मात् अयं सिद्धान्तः तृतीयसिद्धान्तत्वेन स्थापितः वर्तते तत्र भवता मम्मटाचार्येण। पुनश्च चतुर्थः सिद्धान्तः यो हि सर्वोत्तमः सिद्धान्तः वर्तते अभिनवगुप्तपादाचार्याणाम्। अयं हि सिद्धान्तः अभिव्यक्तिवाद नाम्ना तावत् प्रथते। अयं सिद्धान्तः सर्वातिशायी वर्तते। एतस्मात् कारणात् चतुर्थक्रमे अयं सिद्धान्तः प्रपञ्चितः वर्तते। एतस्य सिद्धान्तस्य भवन्तः अध्ययनं प्रस्तूयमान पाठे अस्मिन् करिष्यन्ति। तदनु अभिनवगुप्तः रसस्य अलौकिकतामपि साधयत्। यत् रसः सर्वथा अलौकिकः भवति। कथं रसः अलौकिकः भवति भवन्तः इत्यपि ज्ञानं प्रस्तूयमान पाठेन करिष्यन्ति। तदनन्तरं मम्मटेन रसस्य यत् स्वरूपं पूर्वं निर्धारितम् आसीत् तद्धिया साम्प्रतं कोऽयं रसः, कति च रसाः इत्याकाङ्क्षायां मम्मटः तावत् एतस्मिन्नेव पाठे रसान् विवेचयिष्यति। भवन्तः मम्मटधिया रसानां वर्णनं श्रोष्यन्ति। भवन्तः सर्वप्रथमम् आचार्य अभिनवगुप्तस्य रससम्मतं यत् मतं वर्तते तद् भवतां समेषां पुरस्तात् उपस्थापयामि। अभिनवगुप्तमते स्थायिनो विभावादिभिः संयोगात् व्यङ्ग्यव्यञ्जकसम्बन्धात् रसस्य
निष्पत्ति अभिव्यक्ति इति सूत्रार्थः। लोके नायकयोः मिथः चेष्टां समीक्ष्य तयोः रत्यादिकस्य अनुमाने लब्धपाटवाः सहृदया यदा समुचित ललित सन्निवेश चारु काव्यं पठन्ति नाट्यं वा पश्यन्ति तदा काव्येन प्रतिपादितान् नटेन अभिनय द्वारा प्रकाशितान् वा कारणत्वादिकं परिहृत्य अलौकिक विभावनादि व्यापारवत्वात् विभावादि व्यपदेशभाजः शकुन्तलादीन् विभावान् चंद्रोद्यानाद्युद्दीपन विभावान् अश्रुपातादीन् अनुभावान् चित्तादीन् व्यभिचारिणः निज सहृदयता सहकारेण भावना विशेष महिम्ना ते शकुन्तलात्व दूषयन्त रमणीयत्वादि विशेष धर्मरहितान् साधारणीकृतान् अवगच्छन्ति। ततस्ते संभूय अन्य शास्त्रेषु अवर्णितत्वात् अलौकिकं व्यंजना व्यापारं प्रादुर्भावयन्ति। ततो व्यंजनया सहृदयानाम् आत्मनः आनंदांसा वर्णभूतम् अज्ञानम् अपसार्यते। ततः सहृदयेषु परिमित प्रमात्रिता अहमस्मि इमे विभावादयो ममैव नान्यस्य इत्यादि रूपा लुप्यते। ततो वेद्यांतर स्पर्श शून्या अपरिमित प्रमात्रिताम् आपन्नानां सहृदयानां चित्तेषु प्राग विनिविष्ट वासना रूपेण स्थितो रत्यादि स्थायी भावो विभावादि संबलितः स्वप्रकाश स्वरूपेण निजस्वरूपानंदेन विषयीक्रियमाणो ब्रह्मास्वादम इव अनुभावयन् अलौकिक चमत्कारकारी श्रृंगारादिको रसः अत्र आत्मा ज्ञातव्यः इत्यादौ ज्ञानरूपस्य आत्मनो ज्ञानस्य विषयीकरणमिव ज्ञानरूपस्य स्थायिनः स्वप्रकाशेन ज्ञानेन विषयीकरणम् अविरुद्धम् समूहालंबनात्मकोऽयं पानकरसन्यायेन चर्व्यमाणः अखण्डः चर्वणायाः उत्पाद विनाशाभ्यां रसे उत्पाद विनाशौ उपचरितौ इमे विभावादयः स्वप्ने तुर्गादय इव रंगरजतादय इव साक्षी भाष्याः सन्ति। वस्तुतो विभावादयो वासना रूपा एव। मतमिदम् आलंकारिक मततया व्यवह्रियते। निष्कर्षः एतस्य सिद्धान्तस्य उपस्थाप्यते भवतां समेषां पुरस्तात्। सामाजिकेषु वासनारूपेण सूक्ष्मतया स्थितः स्थायी काव्य शब्देन अभिनयेन वा उपस्थितेषु विभावादिषु भावनया साधारणतया प्रतीतेषु तैः प्रादुर्भावितेन व्यंजना व्यापारेण अपसारिते अज्ञानावरणे निजस्वरूपानंदेन विषयीक्रियमाणः पानकरसन्यायेन विभावादि संबलितो लौकिक चमत्कारकारी रसः। इदानीं रसस्य अलौकिकता सिद्धि कथं भवति इति भवतां समक्षम् उपस्थापयामि। अभिनवगुप्तेन रसः अलौकिकत्वेन रूपेण आख्यातः। अर्थात् कोऽयं रसः अर्थात् रसोऽयं लौकिकेभ्यः सर्वेभ्यः वस्तुभ्यः पृथक् लोके प्राप्यमाणं वस्तु द्विविधम् एकं कार्यरूपम् अपरं च ज्ञाप्यरूपम्। घटः पटादिः कार्यपदार्थः यतः घटपटादिः कस्माचित् कारणात् उत्पद्यते अतः सः घटपटादिः कार्यपदार्थः कथ्यते। तथा चैतस्यजनकः कारणं वा कारकत्वेन कथ्यते। तथा चापनेन विधिना घटपटादि पदार्थः ज्ञानस्य विषयः भवति अतो ज्ञाप्यः भवति। यथा दीपकेन घटः प्रकाशते अतो दीपकद्वारा घटः ज्ञाप्योऽस्ति। पूर्वसिद्धस्य पदार्थस्य यदा केनापि साधनेन ज्ञानं जायते तदा स पदार्थो ज्ञाप्यः कथ्यते। तथा च यः पदार्थः पूर्वसिद्धो नास्ति कारणव्यापारात् उत्पद्यते सः कार्यः कथ्यते। संसारस्य सर्वेपि अनित्याः पदार्थाः कार्ये ज्ञाप्ये चेत् श्रेण्याम् अंतर्भवन्ति किन्तु रसोऽयं न कार्यः न वा ज्ञाप्यः एव। कार्यभूतोऽयं रसः एतदर्थं न भवितुमर्हति यत् कार्यपदार्थः नष्टे स्वनिमित्तेपि तिष्ठति अक्षतम्। यथा कुम्भकारेण निर्मित घटः स्वनिमित्ते मृतेपि कुम्भकारे तिष्ठति तद्वत् यदि रसः कार्यः तर्हि तस्य निमित्तकारणं विभावादिरेव। अतः नष्टे विभावादौ कारणे रसः अक्षतं तिष्ठेत्
किंतु सह विभावादि जीवितावधिरेव भवति, अर्थात यावत् विभावादि प्रतीयते तावन्मात्र कालमेव रसस्य अस्तित्वं तिष्ठति, न पश्चात् इति भावः। अतो रसो न कार्यः, तदनु रसो ज्ञाप्योऽपि न भवितुम् अर्हति, यतः ज्ञाप्य पदार्थः ज्ञानात् पूर्वमपि अवतिष्ठते, पश्चात् चापि। अतो रसो न ज्ञाप्यः, यतः रसस्य सत्ता अनुभवात् न प्राक् भवति न च पश्चादेव। यावत् रसः अनुभूयते तावन्मात्रमेव तत्सत्ता। अतः रसः कार्यज्ञाप्याभ्यां द्वाभ्यामेव लौकिकवस्तुभ्यां पृथक् एव। तस्मात् कारणात् रसः अलौकिकः। संदर्भमेनं मम्मटः प्रतिपादयति। स च न कार्यः विभावादिविनाशेऽपि तस्य संभव प्रसंगात् नापि ज्ञाप्यः सिद्धस्य तस्य असंभवात् अपितु विभावादिभिर्व्यञ्जितश्चर्वणीयः। युक्त्यन्तरेणापि रसस्य अलौकिकता सिद्धि जायते। कथं युक्त्यन्तरेण रसस्य अलौकिकतायाः सिद्धिर्भवति भवन्तः पश्यन्तु। रसस्य अलौकिकता प्रतिपादक प्रथमयुक्तौ मम्मटेन विभावादिभिर्व्यञ्जितश्चर्वणीयः इति प्रत्यपादि। अत्र प्रश्नोऽयं समुपतिष्ठते यत् रसः न कार्यः न वा ज्ञाप्यः एव, तथापि भवान् मम्मटः कथयति सः विभावादिभिर्व्यञ्जितः चर्वणीयः। कथमिदं वाक्यं संगच्छते? यतः संसारे द्वे एव कारणे भवतः, एकं कारकम् अपरं च ज्ञापकम्। यदि रसो न कार्यः तर्हि तस्य कारक हेतुरपि न भवेत्। कारक ज्ञापकाभ्यां व्यतिरिक्तः हेतु अन्यो न भवति इति सिद्धमेव। तर्हि विभावादिः रसस्य व्यञ्जकः कथं भवितुम् अर्हेत् इति प्रश्ने मम्मटः उत्तरति। कारक ज्ञापकाभ्याम् अन्यत् क्व दृष्टम् इति चेत् न क्वचित् दृष्टम् इत्यलौकिकत्व सिद्धेर्भूषणमेतन्न दूषणं। मम्मटस्य तादृशे कृते प्रश्ने उत्तरस्य आशयोऽयं यत् व्यञ्जक हेतु विभावादिः ताभ्यां द्वाभ्यामेव कारक ज्ञापकाभ्यां विलक्षणः वर्तते, तस्मात् सः अलौकिकः। अतः इदं रसस्य अलौकिकता सिद्धेः भूषणमेव न च दूषणम् इति। प्रथमयुक्तौ रसः न कार्यः न ज्ञाप्यः अतः सः अलौकिकः इति रूपेण अलौकिकता सिद्धि विहिता आसीत् मम्मटेन। द्वितीययुक्तौ रसस्य हेतु न कारको न ज्ञापको अस्ति, अतएव सः अलौकिकः। रससूत्रे विभावादीनां सम्मिलित निर्देश रहस्यम्। अस्मिन् भरतसूत्रे विविधैः आचार्यैः व्याख्या कृता। तत्तद्व्याख्यायाः मूलं कारणं सामाजिकेषु रसानुभूति प्रतिपादन प्रयासः एव। किन्तु इतोपि एका शंका जागर्ति भरतरससूत्रे तस्मिन् यत् प्रत्येकं रसस्य विभावाः अनुभावाः व्यभिचारिणः पृथक् पृथक् भवन्ति, अतस्ते कथं न पृथक् पृथक् उक्ताः इत्याशंकायां मम्मटो ब्रूते। व्याघ्रादयो विभावाः भयानकस्य इव वीराद्भुतरौद्राणाम्, अश्रुपातादयोनुभावाः श्रृंगारस्य इव करुणभयानकयोः, चिन्तादयो व्यभिचारिणः श्रृंगारस्येव वीरकरुणभयानकानाम् इति पृथक् अनैकान्तिकत्वात् सूत्रे मिलिता निर्दिष्टाः। अर्थात् व्याघ्रादि विभावः भयानक रसे यथा भवति तथैव वीरे अद्भुते रौद्रे च रसेपि भवितुम् अर्हति। अतः विभावाः पृथक् पृथक् रसाय पृथक् पृथक् नोक्ताः। अश्रुपातादि अनुभावः यथा श्रृंगारे तथा करुणे भयानके च रसेपि भवितुम् अर्हति। अतोऽनुभावाः पृथक् पृथक् रसाय पृथक् पृथक् नोक्ताः। इत्थमेव चिन्तादयो व्यभिचारिणः यथा श्रृंगारे प्रयुज्यन्ते दृश्यन्ते वा तथैव वीरे करुणे भयानके वा रसेपि भवितुम् अर्हन्ति। अतो व्यभिचारिणः पृथक् पृथक् रसाय पृथक् पृथक् नोक्ताः, प्रत्युत सम्मिलित रूपेणैव कथिताः इत्याशयः। विभावादेः अनुक्तत्वे आक्षेपद्वारा बोधनम्। रसनिष्पत्ति विषये इतोपि एका शंका जायते यत् विभावानुभाव व्यभिचारिणां सम्मिलित संयोगात् एव रसनिष्पत्तिर्जायते, किन्तु यदि क्वचित् एतेषु विभावानुभाव व्यभिचारिषु एकस्य द्वयोर्वा अनुपस्थितिः स्यात् तदा रसनिष्पत्तिः कथं जायेत इति प्रश्ने समुत्थिते मम्मटाचार्यः समादधाति।
विविधेन उदाहरणेन तद्यथा बियदलिमलिनाम्बु गर्भमेघं मधुकरकोकिलकूजितैर्दिशां श्रीः धरणिरभिनवाङ्कुराङ्कटङ्का प्रणति परे दैते प्रसीद मुग्धे। मानिनीं प्रति सख्या उक्तिरियम्। हे मुग्धे, हे विवेक रहिते, मानभंगावश्यम भावेपि मानत्यागात् इति भावः। प्रणति परे मुहुर्मुहु प्रणामशालिनी दैते प्रेम पात्रे न तु स्वामी मात्रे प्रसीद तद्विषये प्रसादं कुरु। यतो हि अत्र बहुतरोद्दीपक सामग्री सत्वात् अवश्यं भावी ते मानभंगः इति तव गौरव रक्षा न भविष्यति इति भावः। तामेव मानभंग सामग्रीम् आह। वियत् आकाशम् अलयो भ्रमराः तद्वत् मलिना अत्यंत कृष्णा अम्बुगर्भे येषां ते अम्बुगर्भाः ततः अलिमलिना अम्बुगर्भाः मेघाः यत्र तादृशं बियदलि मलिनाम्बु गर्भमेघं मधुकर कोकिलयोः सहितयोः कूजितैः प्रावृषि कोकिलकूजिता भावेपि मुग्धायां भय प्रदर्शनार्थं सख्याः प्रतारणोक्तिरियम् इति केचित् व्याख्यातारो व्याख्यान्ति। केचित् तु वर्षास्वपि कोकिला माद्यन्ति इति। वस्तुतस्तु मधुकरा एव सुखकरत्वात् कोकिला इति रूपकम्। तत्कूजितैः दिशां श्रीः शोभा धरणिः भूमिः अभिनवा नूतना अंकुरा एव अंके उत्संगे टंका पाषाण भेदकाः मर्म भेदित्वात् पाषाण प्राय कठिन मानभंजकत्वाद् वा यस्यां सा तादृशी। अत्र केवलं मुग्धा दैत रूपस्य आलम्बन विभावस्य वर्षाकालिक मेघ रूपस्य उद्दीपन विभावस्य च वर्णनं नान्यस्य अनुभावस्य न च व्यभिचारिणः। अतोत्र ययोः अनुभाव व्यभिचारिणोः वर्णनं नास्ति तयोः आक्षेपेण बोधो जायते। इदानीं मम्मटः द्वितीयम् उदाहरणम् उपन्यस्यति। परिमृदितमृडाली ग्लानमंगं प्रवृत्तिः कथमपि परिवार प्रार्थनाभिः क्रियासु कलयति च हिमांशोर्निष्कलङ्कस्य लक्ष्मीम् अभिनव करिदन्तच्छेदकान्तः कपोलः। मालती माधव प्रकरणे प्रथमाङ्के माधवस्य मकरन्दं पात्रविशेषं प्रति मालत्याः अवस्था वर्णनोक्तिरियम्। अस्याः मालत्याः अंगं परिमृदिता कराभ्यां शिथिलीकृता या मृडाली बालमृडालं तद्वत् म्लानम् अंगमिति जात्यभिप्रायेण एकवचनम्। तथा क्रियासु शरीर मात्र धारणोपयोगिनीषु वहवीषु परिवारस्य सखी सार्थस्य प्रार्थनाभिः वहवीभिः कथमपि अनिच्छन्त्या अपि बलात्कारेण प्रवृत्तिः सकृत् उपक्रममात्रं न तु चेष्टादि तेन आलस्यातिशयो विषय वैतृष्ण्यं वा व्यज्यते। अस्याः कपोलः अभिनवस्य कर्णो यो दन्तस्तस्य यच्छेदः छिन्नो भागः तद्वत् कान्तः दन्तस्य कोमलत्वेन आसु रक्तसंबन्धात् अलक्तक मिश्र दुग्ध वर्णराभः अथवा अभिनवो यः करिदन्तः तद्वत् कान्तः तेन गौरवोत्कर्षः ईदृशोऽपि निष्कलङ्कस्य कला मात्रावशिष्टस्य हिमांशोश्चन्द्रस्य लक्ष्मीं शोभां न कलयति धारयति। अनेन क्षमता व्यज्यते। एक पार्श्वशयनात् किंचित् अवक्षेकेन रक्तता किंचित् अवच्छेदेन पाण्डुता इति कपोलः इत्येकवचनम्। आभ्यामेव न शोभाच्युति इति कान्तलक्ष्मी पदेभ्यः व्यज्यते। इत्थं प्रस्तुते पद्ये केवलम् अनुभवानाम् अंगग्लानि भूतानाम् एव वर्णनं वर्तते। विभावस्य व्यभिचारिणश्च आक्षेपः क्रियतेऽत्र। इदानीं मम्मटः तादृशम् उदाहरणं स्थापयति यत्र केवलं व्यभिचारिणः एव उपात्ताः भवेयुः, न विभावाः न च अनुभावाः। यथा दूरादुत्सुकमागते विवलितं सम्भाषिणीस्फारितं संश्लिष्यत्यरुणं गृहीतवसने किञ्चाञ्चित् भ्रूलतं
मानिन्याश्चरणानतिव्यतिकरे वाष्पाम्बुपूर्णेक्षणं चक्षुर्जातमहो प्रपञ्चचतुरं जातागसी प्रेयसी। निराकरणेन प्रसादनान्निवृत्तस्य नायकस्य पुनरागमने जातभावायाः मानिन्याश्चक्षुः क्रियावर्णनमिदं। जातम आगह अपराधो यस्मात् प्रसंगतः तथा भूते न तु कृतागसी मत्तो जातम न तु मया कृतम इति न्यायात् अतएव प्रेयसी प्रीतिपात्रे न तु स्वामी मात्रे मानिन्याः मानवत्याः चक्षु प्रपंचे विचित्र व्यापार बाहुल्ये चतुरम कुशलम जातम। अहो पदमत्र चातुर्य दर्शनार्थ विस्मये प्रपंच चातुर्यम एव प्रपंचयति दूरादृष्टे इति शेषः। उत्सुकम इतोन्यत्र वा यातीति शंकया उत्कंठा सूचक चेष्टा विशेषशाली आगते समीपं प्राप्ते विवलितं दूरतः पश्यन्त्याः मम औत्सुक्यम अनेन ज्ञातमिति लज्जया तिर्यक्कृतं पूर्व निराकरण लज्जया संकुचितं वा संभाषिणी सम्यक भाषिणी स्फारितं विकसितं संश्लिष्यति सान्निध्यं प्राप्नुवति अरुणम आरक्तम अतएव क्रोधात् सविधं त्यक्त्वा स्थानान्तरं गच्छन्त्याः गृहीत वसने गृहीत चौलांचले किंचेति समुच्चयार्थे किंचित इत्यर्थे वा किंचित अंचिता कुटिलीकृता भ्रूलता येन तथा भूतं चरणयोः आनतिः प्रणामः तस्य व्यतिकरः संबंधः समूहो वा यस्य तथा भूते वाष्पाम्बु अश्रुजलं तेन पूर्णम् ईक्षणं यस्य तथा भूतं। अम्बुपदमत्र बाहुल्य सूचनाय ईक्षण पदे गोलकाधिष्ठान तेजः परं गोलकस्य अश्रुपूर्णतायै एव तत्पूर्णत्वेन उपचारः। चक्षुर्जातमित्यत्र चक्षुपदं गोलकपरं वस्तुतस्तु वाष्पाम्बुना पूर्णं समाप्तम् ईक्षणं दर्शनं यस्य इत्यर्थः। प्रस्तुत पद्ये मुख्य रूपेण केवलं व्यभिचारी भावानामेव औत्सुक्यादीनामेव वर्णनं वर्तते अतोत्र विभावस्य अनुभावस्य च आक्षेपो जायते। आद्ये वियदली इति पद्ये विभावानां मुग्धादयित मेघादि रूपाणां आलम्बनोद्दीपन कारणानां द्वितीये परिमृदेति पद्ये अनुभावानां अंगग्लानि विषय वैतृष्ण्य पाण्डुक क्षामतादि रूपाणां कार्याणां तृतीये दूरात् उत्सुकमिति पद्ये व्यभिचारिणाम् औत्सुक्य व्रीडादि रूपाणां सहकारिणामेव केवलानां स्थितिः वर्तते न सर्वेषां विभावानुभाव व्यभिचारिणां। सर्वेषु उक्तेषु त्रिषु श्लोकेषु उदाहरणेषु वा समम स्थितिः इति भावः। एवं अवस्थायामपि रसनिष्पत्तौ न हानिः यतः यस्य भावस्य वर्णनं न जायते सः भावः आक्षेपेण गृह्यते। सद्भावश्चेत् विभावादेर्द्वयोरेकस्य वा भवेत् झटित्यन्यतमाक्षेपे तदा दोषो न विद्यते। अर्थात यस्य विभावादेः एकस्य द्वयोः वा सद्भावः उपस्थितिः स्यात् तस्यां दशायाम् अन्यस्य आक्षेपः न दोषावहः। आचार्य विश्वनाथोपि विभावादि आक्षेप निरूपणं स्वग्रन्थे करोति। विश्वनाथ आक्षेप विषयम् इत्थम् उदाहरति यथा दीर्घाक्षं सरबिन्दुकान्तिवदनं बाहूनतावंशयोः संक्षिप्तं निबिडोन्नतस्तनमुरः पार्श्वे प्रमृष्टे इव मध्यः पाणिमितो नितम्बिजगनं पादावुदग्राङ्गुली छन्दो नर्तयितुर्यथेव मनसः सृष्टं तथा स्यावपुः। अत्र मालविकाम् अभिलषतो अग्निमित्रस्य मालविका रूप विभाव मात्र वर्णनेपि संचारिणाम् औत्सुक्यादीनाम् अनुभावानां च नयन विस्फारादीनाम् औचित्याद् एव आक्षेपः जायते। अतः रससूत्रे केवलं मिलितानां विभावानुभाव व्यभिचारिणां संयोगादेव रसनिष्पत्तिः न जायते प्रत्युत एकस्य द्वयो वा कथनादपि आक्षेपतया गृहीतानां विभावानुभाव संचारिणां संयोगादपि रसनिष्पत्तिः जायते इत्याशयः मम्मटस्य। इदानीं भवतां समेषां पुरस्तात् कति रसाः वर्तन्ते इति विषयः उपस्थाप्यते।
इत्थं मम्मटः रसस्वरूपं निरूप्य सामाजिकेषु रसानुभूतिप्रकारं च निरूप्य इदानीं रसान् विभजते। शृङ्गार्यहास्यकरुण रौद्रवीरभयानकाः बिभत्साद्भुतसंज्ञौ चेत् अष्टौ नाट्ये रसाः स्मृताः। इयं कारिका वस्तुतः भरतमुनेः तदीय नाट्यशास्त्रस्य च वर्तते। भरतमुनि कारिकेयं मम्मटेनापि असंशोधितरूपतयैव स्वीकृता। भरतमते नाट्ये अष्टौ एव रसाः भवन्ति। शृङ्गाररसः, हास्यरसः, करुणरसः, रौद्ररसः, वीररसः, भयानकरसः, बीभत्सरसः, अद्भुतरसः च। अत्र प्रथमो रसः शृङ्गारः एव वर्तते। एतस्य रहस्यम् अभिनवगुप्तः प्रकाशयति। तत्र कामस्य सकलजातिसुलभतया अत्यन्तपरिचितत्वेन सर्वान् प्रति हृद्यता इति पूर्वं शृङ्गारः। इदानीं भवतां पुरस्तात् शृङ्गारभेदाः उपस्थाप्यन्ते। शृङ्गारभेदाः क्रमेण प्रथमतया कथनात् मम्मटः शृङ्गाररसं विभजते। तत्र शृङ्गारस्य द्वौ भेदौ संभोगो विप्रलम्बश्च। तत्राद्यः परस्परावलोकन आलिङ्गनाधरपान परिचुम्बनादि अनन्त्वात् अपरिच्छेद्य एक एव गण्यते। तेषु रसेषु मध्ये शृङ्गारो द्विविधो भवति। शृङ्गारो नाम शृङ्गं हि मन्मथोद्भेदस्तदागमनहेतुकः पुरुषप्रमदाभूमि शृङ्गार इति गीयते। अयं हि शृङ्गारः संभोगभेदवान् विप्रलम्बभेदवांश्च मन्यते। तत्र प्रथमः संयोगः शृङ्गारः वस्तुतः परस्पर अवलोकन आलिङ्गनाधरपान परिचुम्बनादि प्रकारैः अनन्तभेदवान् भूत्वापि एकधैव मन्यते। यत्र नायकनायिकौ एकनिष्ठौ भवतः उद्दीपन कारणादि संपृक्तौ च तत्र संभोगः शृङ्गारः। यत्र च इमौ नायिका नायकौ परस्परं वियुक्तौ भवतः दूरदेशगमनत्वादि कारणात् तत्र विप्रलम्भः शृङ्गारः। इदानीं मम्मटः प्रथमं शृङ्गाररसं निरूपयति। शून्यं वासगृहं विलोक्य शयनात् उत्थाय किञ्चिच्छनैर्निद्राव्याजमुपागतस्य सुचिरं निर्वर्ण्यपत्युर्मुखं विश्रब्धं परिचुम्ब्य जातपुलकाम् आलोक्य गण्डस्थलीं लज्जानम्रमुखी प्रियेण हसता बालाचिरं चुम्बिता। अयं संभोगो द्विधा नायिकारब्धो नायकारब्धश्चेति। तत्र आद्यस्य भेदस्य उदाहरणम् इदं पद्यं मम्मटेन अमरुगशतकात् उद्धृतं वर्तते। प्रथमावतीर्ण मदन विकार मुग्धा वर्णन परम पद्यमिदं। वासगृहं शयनागारं शून्यं निर्जनं विलोक्य शून्यत्वेन ज्ञातमपि निवृत्त सखी सत्त्वसंख्यया विशेषेण दृष्ट्वा शयनात् किंचित् अपरकायेन न तु सर्वतः पतिनिद्रा भंगेपि पार्श्वपरिवर्तनेन समाधातुं शक्यत्वात् इति भावः। शनैः वलयादि कारणेन पतिनिद्राभंगो यथा न स्यात् तथा मन्दम् उत्थाय अनुराग जिज्ञासया निद्रायाः त्यागम् उपागतस्य प्राप्तस्य न तु व्याजेन निद्रां सर्वथा तदसंबद्धात् पत्युः न तु प्रियस्य अपूर्व समागमेन अनुद्भिन्न रहस्यत्वात् मुखं सुचिरं यावत् निर्वर्ण्य अनुरागातिशयात् निद्रा निर्णयार्थं च निशेषं वर्णयित्वा दृष्ट्वा वा विश्रब्धं विश्वासयुक्तं यथा स्यात् तथा एतावतापि अभंगेन निद्रायां वास्तविकत्वभ्रमत्वात् परिचुम्ब्य परितः कपोलयोः नेत्रप्रान्तयोश्च चुम्बनं कृत्वा गण्डस्थलीं जातपुलकाम् उत्पन्न रोमाञ्चाम् आलोक्य लज्जया नम्रमुखी सा प्रियेण हसता तव सर्वं रहस्यम् अवगतमिति पूर्वं मत् प्रार्थनयापि न प्रवृत्तासि इदानीं कथमिति वा निद्रा त्याजफलं झटित्येव लब्धम् इति वा हासः। अतः एव प्रियेण चिरं लज्जापगमः संभोगस्वीकारश्च यावत् तावत्पर्यन्तं चुम्बिता इति भावः। अत्र नायकः आलम्बनं शून्यगृह नायक निद्रादि उद्दीपनं मुख निर्वरणन चुंबनादि अनुभावः लज्जाहासत्वादि व्यभिचारी भावः रतिः स्थायी भाव
तज्ञे सामाजिके रसनिष्पत्तिः। अत्र यद्यपि परस्परस्य आलम्बनत्वेन उभयोरपि रतिः प्रतीयते, शून्यं गृहं शयनं चोभयोरुद्दीपनं बालायाः रते उद्दीपनं विभावोनुभावो व्यभिचारिणश्चोक्ता एव नायकरते उद्दीपनं नायिकाचुम्बनं हासादि अनुभावः हास्यव्यङ्गो हर्षो व्यभिचारी भावः तथापि नायक विषयिण्याः नायिका निष्ठायाः रते उद्रेक एव चरवणा विषयः इति सहृदयाः प्रमाणम्। अत्र नायिकारब्धः शृङ्गारो वर्तते। पूर्वं रक्ता भवेन्नारी पुमान् पश्चात् तदङ्गितैः। अर्थात पूर्वं नारी अनुरक्ता भवेत्, पश्चात् नारी चेष्टा भी नायकोपि रक्तो भवेत्, अनुरक्तो भवेत् वा इति नियमात् शून्यं वासगृहम् इत्यादि उदाहरणेऽस्मिन् पूर्वं नायिका एव नायक विषये अनुरक्ता दर्शिता च वर्तते, तां स्वं प्रति अनुरक्तां विलोक्य मुखचुम्बनादि चेष्टां विलोक्य नायकोपि तस्याम् अनुरक्तो दर्शितो वर्तते। अतोऽत्र नायिकारब्धः शृङ्गारो वर्तते। इदानीं प्रस्तुतस्य एतस्य पाठस्य भवतां समक्षं विषयसङ्ग्रहः उपस्थाप्यते। सर्वप्रथमं भवन्तः प्रस्तूयमानपाठेन अभिनवगुप्तपादाचार्याणाम् अभिव्यक्तिवादं पठितवन्तः। अभिनवगुप्तेन कथं तावत् सामाजिकेषु रसानुभूतिप्रतिपादनस्य प्रयासः कृतः इत्यपि भवन्तः सर्वे दृष्टवन्तः एव। तदनु रसस्य अलौकिकता सिद्धिं करोति अभिनवगुप्तः स्वतर्केण। रसस्य अलौकिकता सिद्धि कथं भवति इत्यपि भवन्तः तावत् पठितवन्तः। तदनन्तरम् आचार्य मम्मटः रसानां भेदं करोति। सर्वप्रथमं मम्मटः भरतमुनिमतानुसारमेव रसान् स्थापयति स्वकीये काव्यप्रकाशग्रन्थे। सः श्रृंगार हास्य करुण रौद्र वीर भयानकाः विभत्साद्भुत संज्ञौ चेत् अष्टौ नाट्ये रसाः स्मृताः। भरतमुनिः स्वग्रन्थे नाट्ये अष्टौ रसाः भवन्ति इति प्रतिपादयति। तद्वत् मम्मटोपि तावत् भरतमुनेः अनुसारं स्वग्रन्थे सर्वप्रथमम् अष्टानाम् एव रसानां निरूपणं करोति। यद्यपि मम्मटधिया शान्तोपि नवमः रसः भवति, अर्थात् मम्मटः नवसङ्ख्याकान् रसान् तावत् स्वीकरोति, किन्तु नाट्ये अष्टौ रसाः भवन्ति इति कथयित्वा मम्मटस्य आशयः वर्तते यत् नाट्ये नवमस्य रसस्य उत्पत्तिः भवति न वा इत्यस्मिन् विषये तावत् विवादः वर्तते। किन्तु काव्ये नाटके तावत् नवमस्य रसस्य उपस्थितिः भवति न वा भवति इत्यस्मिन् विवादः वर्तते, किन्तु नाट्ये अष्टौ एव रसाः भवन्ति। तद्धिया मम्मटः सर्वप्रथमं भरतमुनि अनुसारम् अष्टरसान् प्रतिपादयति। पुनश्च किञ्चित् अग्रे गत्वा यद्यपि काव्ये नवरसाः भवन्ति, शान्तस्य रसस्यापि उपस्थितिः भवति, एतस्य अनुभवः तावत् जायते सहृदयानां मनसि। अतः मम्मटः शान्तम् अपि नवमं रसं निरूपयति अग्रे, किन्तु क्रमेण निरूपयति। अत्र तावत् अष्टानां रसानां निरूपणं तावत् मम्मटः करोति। तर्हि अष्टानां रसानां नामग्राहं मम्मटः करोति। भवन्तः तान् रसानां भेदान् ज्ञातवन्तः। तदनन्तरं सर्वप्रथमम् एतेषु अष्टरसेषु मम्मटः शृङ्गाराख्यं रसं निरूपयति। तर्हि शृङ्गारस्य उदाहरणं तावत् मम्मटः ददाति। शून्यं वासगृहं विलोक्य शयनादुत्थाय किञ्चित् शनैः निद्रा व्याज्रमुपागतस्य सुचिरं निर्वर्ण्य पत्युर्मुखं विस्त्रब्धं परिचुम्ब्य जातपुलकाम् आलोक्य गण्डस्थलीं लज्जा नम्रमुखी प्रियेण हसता बालाचिरं चुम्बिता। अत्र तावत् मम्मटः विस्तृतरूपेण अत्र विभावः कः वर्तते, अनुभावः कः वर्तते, व्यभिचारी भावः कः वर्तते, एतेषां निरूपणं मम्मटः अत्र साधयति। भवन्तः पठितवन्तः। एतेन वर्णनेन प्रस्तुतपाठोऽयं तावत् समाप्तिं गच्छति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः।